శ్రీమాత్రే నమిత సహస్రనామ పారాయణంలో ఈరోజు ఒకటి నుంచి పది శ్లోకాలు నేర్చుకుందాం ధ్యానం సిగ్రహం త్రినయ్య మౌళి స్ఫురక శేఖరాం స్మితముఖీ మా పీనవక్షోరు पाणिभ्या मलिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौज्ञां रत्नघटस्थरक्तचरणां ध्यायेत्परमाम्बिका अरुणां करुणातरङ्गिताक्षीं द्रतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरावृतां मयोकैः अहमित्येव विभावये भवानीं ज्ञयेत्पद्मासनस्तां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलशब्देमपद्मां वराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिम् सकलसुरनुतां सर्वसम्पत्प्रदात्रीं सकुङ्कुमविलेपनामलिकचुम्बिकस्तूरिकां समन्तहसितेक्षणां सचर चापपाशाङ्कुशा अशेषजनमोहिनीमरुणमाल्यभूषोज्ज्वलां जपाकुसुमभासुरां जपविदौ स्मरेदम्बिका ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यत उद्यद्भानुसहस्रावा चतुर्बाहुसमन्विता रागस्वरूपपाषाढ्या क्रोधाकाराङ्कुशोज्ज्वल मनोरूपेक्षुकोदण्ड पञ्चतन्मात्रसायका निजारुणप्रभापूर मज्जद्ब्रह्माण्डमण्डल चम्पकाशोकपुन्नाग सौगन्धिकलसत्कच कनत्कोटीरमण्डिता अष्टमीचन्द्रविभ्राज दलिकस्तलशोभित मुखचन्द्रकळङ्काभमृघनाभिविशेषका वदनस्मरमाङ्गल्य गृहतोरणचिल्लिका वक्त्रलक्ष्मीपरे वा चलन्मीनाभलोचना नवचम्पकपुष्पाभ नासादण्डविराजित ताराकान्तितिरस्कारि नासाभरणभासुरा कदम्बमञ्जरी क्लुप्त कर्णपूरमनोहरा ताटङ्कयुगलीभूत तपनोडुपमण्डला पद्मरागशिलादर्श परिभाविकपोलभोः नवविद्रुमबिम्बश्री नित्कारिरदनच्छदा शुद्धविद्याङ्कुराकार द्विजपङ्क्तिद्वयोज्ज्वल कर्पूरवीटिकामोद समाकर्षद्दिगन्तरा ॐ श्रीमात्रे नमः